विश्वजनन्यै नमो नमः। ॐ महालक्ष्म्यै नमो नमः। ॐ विष्णुप्रियायै नमो नमः। ॐ धनप्रदायै नमो नमः। ॐ विश्वजनन्यै नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। नित्यो हि यस्य महिमा न हि मानमेति सत्त्वं महेश भगवन् मघवन्मुखेड्य उत्तिष्ठतिष्ठदमृतैः
अमृतैरिवोक्तैः गीतागमैश्च पुरुधामशालिन् भक्तेषु जागृहि मुदा हि मुदारभावम् तल्पम् विधाय स विशेषहेतो यशेष एष सकलस्वगीतैः त्वम् जागृहि श्रितपते तपते नमस्ते। दृष्ट्वा जनान् विविधकष्टवशान् दयालुः त्रयात्मा बभूव सकलार्तिहरोऽत्र दत्तः अत्रेर्मुनेः सुतपसोऽपि फलम् च दातुम् बुद्ध्यस्व सत्त्वमिहयन् महिमानि यक्तः आयात्यशेष विनुतोऽपि अवगाहनाय दत्तोऽधुनेति सुरसिन्धुरपेक्षते त्वाम् क्षेत्रे तथैव गुरुसंज्ञकयेत्यसिद्धाः तस्तुस्तवाच मननेश विनोदयात् प्राक्। सन्ध्यामुपासितुम् अजोऽप्यधुनागमिष्यति आकाङ्क्षते कृतिजन प्रतिवीक्षते त्वाम् कृष्णातटेऽपि नरसिंहसुवाटिकायाम् सारार्थिककृतिजन प्रतिवीक्षते त्वाम् गान्धर्वसंज्ञकपुरे विसुभाविकास्ते ध्यानात्तमत्र भगवान् समुपैष्यतीति मत्वास्तुराचरित संनियराप्लवाद्या उत्तिष्ठ देव भगवन् न तयेव शीघ्रम्। खगगणान् सुचिरम् प्रसुप्तान् उत्पादयत्यरुणका अधिरुह्य तूषाः काषायवस्त्रमपि धानम् अपावृणूद्य अन्ताक्ष्य अग्रजोऽयम् अवलोकयतम् पुरस्तात् शाटीनिभाभ्रपटलानि तवेन्द्रकाष्ठा भागम् यतीन्द्ररुरुधुर् गरुडाग्रजोतः अस्माभिरीश विधितोऽह्युदितोऽयमेवम् चन्द्रोऽपि ते मुखरुचिम् चिरगाम् जगारि। द्वारेऽर्जुनस्तव च तिष्ठति कार्तवीर्यः प्रह्लादयेष यदुरेष मदालसाजः त्वाम् द्रष्टुकामयितरे मुनयोऽपि चागुम्
उत्तिष्ठ दर्शय निजम् सुमुखम् प्रसीद। एवम् प्रबुद्ध इव संस्थवनादभूत् समालाम् कमण्डलुमतो डमरुम् त्रिशूलम् चक्रम् च शङ्खमुपरि स्वकरैर्ददानो नित्यम् स मामवतु भावितवासुदेवः।